नमस्कार मेरे सनातनी परिवार, हम हिंदुस्तानी चैनल पर आप सभी का बहुत बहुत स्वागत है। मित्रों, आज हम बताएंगे विष्णु सहस्त्र नाम स्तोत्र और उसका पाठ करेंगे। तो आप भी हमारे साथ ये पाठ जरूर करना, क्योंकि विष्णु सहस्त्र नाम का जो पाठ है वो सुख, ऐश्वर्य, संपन्नता, सफलता, आरोग्य एवं सौभाग्य देने वाला, सभी प्रकार के मनोकामना पूर्ण करने वाला स्तोत्र है और बहुत ही पावरफुल स्तोत्र है। तो मित्रों, अगर आप इसको नित्य सुनते हैं तो बहुत ही अच्छा है, लेकिन आज एकादशी के दिन सुनना मत भूलना। तो शुरू करते हैं विष्णु सहस्त्र नाम स्तोत्र। ओम नमो भगवते वासुदेवाय नमः। ओम विश्वं विष्णुः वषट्कारो भूतभव्य भवत्प्रभुः भूतकृत भूतभृत भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमं गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षर एव च। योगो योगविदां नेता प्रधानः पुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवः स्थाणुः भूतादिः निधिः अव्ययः संभवो भावनो भर्ता प्रभुः ईश्वरः स्वयंभुः शंभुः आदित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमर प्रभुः विश्वकर्मा मनुत्वष्टा स्थविष्ठः स्थविरो ध्रुवः अग्रायः शाश्वत कृष्ण लोहिताक्षः प्रतर्दनः प्रभुतः त्रिकधामः पवित्रं मंगलं परम ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेघावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतघ्नः कृतिः आत्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धिः सिद्धिः सर्वादिः अच्युतः वृषाकपिः अमेयात्मा सर्वयोगविनिः श्रुतः वसुः वसु मनाः सत्यः समात्मा समितः समः अमोघः पुंडरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्वयोनिः शुचिस्रवः अमृतः शाश्वतः स्थाणुः वरारोहो महातपः सर्वगः सर्वविद्भानो विश्वक्सेना जनार्दनः वेदो वेदविदो अव्यंगो वेदांगो वेदवित् कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यः चतुर्द्रष्टः चतुर्भुजः भ्राजिष्णु भोजनं भोक्ता सहिष्णुः जगदादिजः अनभो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिः ऊर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वेद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिः महावीर्यो महाशक्तिः महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृदृक् महेश्वासो महीभर्ता श्रीनिवासः शतांगतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दापतिः मरीचिः दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्योः सर्वदक्षिणः सनधाता सन्धिमान् स्थिरः अजो दुर्मुषणः शास्ता विश्रुतात्मा सुरार्यः गुरुः गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो अनिमिषः सर्ववाचस्पतिः उदारतिः अग्रणीः ग्रामणीः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अह संवर्तको वहनीयो अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग् विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुः जनो नारायणो नरः असंख्येयो अप्रमेयात्मा विशिष्टः श्रेष्ठकृत शुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानस्य विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः
नैकरूपो बृहद्रूपः सिपिविष्टः प्रकाशनः ओजः तेजो द्युतिधरः प्रकाश आत्मा प्रतापनः रुद्धः स्पष्टाक्षरो मन्त्रः चन्द्रांशुः भास्कर द्युतिः अमृतांशोद्भवो भानुः शशिबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्मः पराक्रमः भूतभव्य भवन्नाथः पवनः पावनो अनलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृतयुगावर्तो नैकमायो महाशनः अदृश्य व्यक्तरूपस्य सहस्रचित् अनन्तचित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहो महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपामनिधिरधिष्ठानम् अप्रमतः प्रतिष्ठितः स्कन्दः स्कन्दरहद्धर सूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेवः पुरन्दरः अशोकः तारणः तारः शूरः शौरिः जनेश्वरः अनुकूलः सतावर्तः पद्मनिवेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्षि रुद्धो रुद्धात्मा महाक्षो गरुडध्वजः अतुलः सर्वो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समन्तिजयः वीक्षरो रोहितो मार्गो हेतुः दामोदरः शहः महीधरो महाभागो वेगवान् अमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्धि परमस्पष्टः तुष्टः पुष्टः सुभीक्षणः रामो विरामो वीरजो मार्गो नेयो नयो अनयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुः सुदर्शनः कालः परमेष्टिपरिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरः स्थाणुः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्वीणः स्थविष्टो अभूर्धर्मयूपो महामखः नक्षत्रनेमिः नक्षत्री क्षमः शामः शमिहनः यज्ञ ईच्यो महेज्यश्च क्रतुः क्षत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञान उत्तमम् सुरतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुरत मनोहरो चित्क्रोधो वीरबाहुर्विदारणः स्वापनः स्ववसो व्यापी नैकात्मानैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्त धर्मकृत धर्मी सदक्षरम् अक्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गभस्तिनेमिः सप्तस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवकृद्गुरुः उत्तरो गोपतिर्गुप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमको अमृतपः सोमः पुरुजित् पुरुषोत्तमः विनयो जयः सत्यसन्धो दासार्हः सात्वताम्पतिः जीवो विनयिता साक्षी मुकुंदो अमित विक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तक अन्तकः अजो महार्ह स्वाभाव्यो चितामित्र प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतघ्नो मेदिनीपतिः त्रिपदत् स्त्रीदशाध्यक्षो महाशृङ्गः कृतान्तकृत महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदाः स्वाङ्गो जितः कृष्णो दृढसङ्कर्षणो अच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुः गतिसत्तमः सुधन्वाखण्डपरशुदारुणो द्रविणप्रदः दिवस्पृक् सर्वव्यासो वाचस्पतिः अयोनिजः त्रिसामा सामगः शाम निर्वाणं भेषजं विशक् संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणं
शुभांगः शांतिदः स्रष्टा कुमुदः क्वलैषयः कुहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृत् शिवः श्रीवत्वक्षाः श्रीवासः श्रीपतिः श्रीमतांवरः श्रीदः श्रीसः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वंगः सतानंदो नंदीज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्ति छिन्न संशयः उदीर्णः सर्वतः चक्षुरनिशः शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिस्मान अर्चितः कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमि निहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामिकान्तः कृतागमः अनिर्देशो वपुविष्णुः वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्माग्नो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतु महार्यज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सकृतिः सत्ता सद्बुद्धिः सत्परायणः सुरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासो निलयो अनलः दर्पहा दर्पदो द्रक्तो दुर्धरो अथा पराजितः विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः सतमूर्तिः सताननः एकोनेकः सवः कः किं यत् तत्पद अनुत्तमम् लोकबन्धुः लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगः चद नांगदी वीरहा विषमः शून्यो धृताशीर चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेघ मेधजोधन्यः सत्यमेधाधराधरः तेजोरुषो द्युतिधरः सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृंगो गदाग्रजः चतुर्मूर्तिः चतुर्बाहुः चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो अनिलः अमृतासो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृतः सिद्धः शत्रुजित् शत्रुतापनः न्यग्रधोदुम्बरो अश्वत्थः चाणुरान्ध्रनिषूदनः सहस्राची सप्तजीवः सप्तेधाः सप्तवाहनः अमूर्तिरनघो अचिन्त्यो भयकृद्भयनाशनः अणुः बृहत्कृशः स्थूलो गुणभ्रूर्निर्गुणो महान् अधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः भारभृत् कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सतवान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रिया हो अहर प्रियकृत्प्रीतिवर्धनः विहाय सगति ज्योतिः सुरुचि भूतभुग् विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो भूतभूतभोक्ता सुखदो नेकजोग्रजः अनिर्वीणः सदा महर्षि लोकाधिष्ठानमद्भुतः
सनातन सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम्यजितशासनः शब्दातिगः शब्दसहः शिशिरः सर्वरिकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणां वरः विद्वत्तमो वितभयः पुण्यश्रवणकीर्तनः उत्तारण दुष्कृतिः पुण्यदुःस्वप्ननाशनः वीरः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीः जितमन्युः भयापहः चतुरस्रो गम्भीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहास प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञि यज्ञभुग् यज्ञसाधनः यज्ञान्तृत् यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः श्यामगायनः देवकीनन्दनः स्रष्टा क्षितिशः पापनाशनः शङ्खपुरुनन्दकी चक्री सार्गन्धन्वाद गदाधरः रथाङ्गपाणिरक्षोभ्यः शौरप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति श्रीमान्नारायणो विष्णु वासुदेवोऽभिरक्षतु वासुदेवोऽभिरक्षतु ॐ नमो भगवते वासुदेवाय।